प्रयुञ्जुवः। श्रीगुं श्रद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्दुभिः अस्य प्राणादपानात्यन्तक्षरति रोचना व्याख्यन्महिषः यद्वा आक्रुद्धः पलोपमन्युना यदवर्त्य सुगल्पभग्ने तत्तव पुरस्तो दीपयामसि यत्ते मन्युपदोक्तस्य पृथिवीमनुषद्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः प्रीणायुश्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदने सत्यायने सीद समुद्रवती सावित्री हनो देवी मह्यङ्गी महीरणी नमो व्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषिणी इन्द्रपत्नी व्यापिनी सुरसरिदिहा वायुमती जलशयनी श्रियं धाराजा सत्यन्धोपरि मेदिनी श्वोपरि दत्तं परिकाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीः प्रियसखीं देवीं नमाम्यच्युतवल्लभाम्। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो ललाः प्रचोदयात्। मेदिनी देवी वसुन्धरा महीं देवीं विष्णुपत्नीमजूर्यां प्रतीची मे नागुं हविषा यजामः। श्रेदा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छोन्नैतिश्रव इच्छमाना पुण्यग्श्लोकं यजमानाय गृह्णवति। ॐ।